संस्कृत शिक्षा विभाग राजस्थान सर्वकार अहम अनिल कुमार सोनी प्राध्यापक विद्यार्थिनः कनिष्ठोपाध्याय कक्षायां भवतां स्वागतम् अस्ति। कनिष्ठोपाध्याय कक्षायां साहित्यशास्त्र विषये काव्यशास्त्रालोकः प्रथमो भागः नामकं पुस्तकं पाठ्यक्रमे निर्धारितम् अस्ति। साहित्यशास्त्रं काव्यशास्त्रालोकः प्रथमो भागः अस्य पुस्तकस्य वयम् अद्य पृष्ठसंख्या 74 75 च पठिष्यामः। महाकवि कालिदास विरचितं रघुवंशं महाकाव्यं प्रथमः सर्गः इति भवतां पाठ्यक्रमे काव्यशास्त्रालोकपुस्तके निर्धारितम् अस्ति। पृष्ठसंख्या 74 75 च उपरि महाकवि कालिदासस्य परिचयः लिखितः अस्ति। रघुवंशं महाकाव्यस्य रचनाकारः महाकवि कालिदासः आसीत्। अतएव वयं सर्वप्रथमं कालिदासस्य व्यक्तित्वं कृतित्वं च पठिष्यामः। महाकवि कालिदासः पश्यन्तु भवन्तः यत् काव्यशास्त्रालोकः प्रथमो भागः इति नामकं पुस्तकं यद् वर्तते तस्य पुस्तकस्य पृष्ठसंख्या 74 75 चोपरि इदं वर्णनं विहितम् अस्ति। महाकवि कालिदासस्य परिचयः तत्र यथा लिखितं तथैव अत्र वीडियो माध्यमेन प्रस्तूयते। महाकविः कालिदासः न केवलं प्राचीनकाले अपितु वर्तमानकालेपि इयं संस्कृतभाषा स्वीयग्रन्थानामाधारेण स्वीयज्ञानप्रकाशेन च संपूर्णसंसारे एव अद्वितीया विद्यते। अर्थात संस्कृत भाषा स्वग्रंथानाम् आधारेण स्वज्ञानप्रकाशेन च संपूर्णेऽपि विश्वे अनुपमा अस्ति। एतदपि सत्यमेव यत् यदा संस्कृत भाषा सार्वत्रिकरूपेण विद्यमाना आसीत् तदा भारतदेशोऽयं सर्वेषु क्षेत्रेषु प्रथमस्थाने विद्यमानः आसीत्। अत्र उक्तम् अस्ति यत् संस्कृतभाषा यस्मिन् काले सार्वत्रिकरूपेण विद्यमाना आसीत् तदा भारतदेशस्य स्थानं सम्पूर्णे अपि विश्वे प्रथमम् आसीत्। अस्यां वैदिक लौकिक संस्कृत भाषायां अनेकैः महाकविभिः अनेके ग्रन्थाः लिखिताः। वैदिक संस्कृत भाषायां लौकिक संस्कृत भाषायां च महाकवयः अनेकान् ग्रन्थान् लिखितवन्तः। एतेषां महाकवीनां चर्चा प्रसंगे महाकविः कालिदासस्य नाम विश्वविश्रुतम् इति वयं जानीम एव। कालिदासः सर्वप्रसिद्धः आसीत्, मूर्धन्यः कविः आसीत् इति स्वीकुर्मः। महाकविरयं संस्कृतस्य सर्वश्रेष्ठः कविः, नाटककारः, कविताकामिन्यः विलासश्च विद्यते।
अयम अर्थात महाकवि कालिदासः अयम भारतीय साहित्यस्य सर्वश्रेष्ठः विभूतिः प्राचीन भारतीय अंतरात्मनः प्रतिनिधिश्च। अस्य महाकवेः रचनासु भारतीय संस्कृतेः प्राणतत्त्वानि सन्निहितानि सन्ति। भवन्तः जानन्ति एव यद् भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। तु अत्र एवं लिखितम् अस्ति यद् कालिदास महाकविः प्रसिद्धः सर्वश्रेष्ठः विभूतिः तु आसीदेव, परञ्च तस्य महाकवेः रचनासु भारतीय संस्कृतेः प्राणतत्त्वानि अपि सन्निहितानि सन्ति। एतस्य रचनाः शिष्टविद्वद्भ्यः सामान्यशिक्षितेभ्यश्च समानरूपेण रोचन्ते। महाकवि कालिदासस्य रचनासु नवरसानां रसास्वादनं कर्तुं शक्यते। अत्र शृङ्गारवीरादि नवरसानां चर्चा क्रियते। नवरसानां नामानि सन्ति यथा शृङ्गार, हास्यकरुण, रौद्रवीरभयानकः, बीभत्सोद्भुत इत्यष्टौ, शान्तोऽपि नवमो रसः। कालिदासस्य स्थितिकालः संस्कृतभाषायाः महाकविभिः स्वीयजीवनवृत्तस्थानसमयादिविषये प्रायशः अल्पमेव लिखितम् उक्तञ्च। अतएव तेषां समयादि निर्धारणक्रमे निश्चयात्मकरूपेण किमपि वक्तुं न शक्यते। वस्तुतः संस्कृतभाषायाः महाकविभिः स्वजीवनविषये स्वजीवनवृत्तविषये अल्पमेव लिखितवन्तः। अस्मात् तेषां समयनिर्धारणक्रमे समस्या भवति। इयमेव स्थितिः महाकवि कालिदासस्य विषये अपि विद्यते। अर्थात् कालिदासस्य स्थितिकालम् अपि सुस्पष्टं नास्ति। भारतीय जनश्रुतेराधारेण कालिदासः राज्ञः विक्रमादित्यस्य नवरत्नेषु प्रमुखः आसीत्। तेषां नवरत्नानां नामानि अत्र उल्लिखितानि सन्ति। धन्वन्तरि, क्षपणक, अमरसिंह, शंकु, वेतालभट्टघट्टखर्पर कालिदासः, ख्यातो वराहमिहिरो, नृप्तेः सभायां रत्नानि वै वररुचिर्नवविक्रमश्च। पृथक् पृथक् वदामि एतेषां नामानि। धन्वन्तरिः, क्षपणकः, अमरसिंहः, शंकुः अथवा शंकुकः, वेतालभट्टः, घट्टखर्परः, कालिदासः, वराहमिहिरः, वररुचिः च। एते सर्वे विद्वांसः राज्ञः विक्रमादित्यस्य सभापण्डिताः, सभाविद्वांसः वा आसन्। एतेन प्रमाणेन विभिन्नविद्वद्भिः कालिदासस्य स्थितिकालः षष्ठीशताब्दी ईस्वीतः प्रारभ्य प्रथमशताब्दीपर्यन्तम् अनुमीयते। तात्पर्यमस्ति यत् प्रथमशताब्दी ख्रीस्ताब्दतः षष्ठीशताब्दी ख्रीस्ताब्दपर्यन्तं कालिदासस्य स्थितिकालः स्वीक्रियते। महाकवि कालिदासस्य रचनाः। यद्यपि महाकवि कालिदासस्य नाम्ना अनेके ग्रन्थाः प्राप्यन्ते, पुनरपि अस्य महाकवेः सप्तरचनास्तु प्रामाणीक्रियन्ते एव। अर्थात् विद्वांसः सप्तरचनाः अस्य प्रामाणिकाः रचनाः स्वीकुर्वन्ति। एतासां संक्षिप्तपरिचयः अत्र प्रस्तूयते। महाकाव्यद्वयम्। प्रथमं रघुवंशं महाकाव्यम्।
इदं 19 सर्गाणां महाकाव्यम् अस्ति। एतेषु सर्गेषु महाकविना कालिदासेन इक्ष्वाकुवंशीयानां 29 राज्यां वर्णनं कृतम् अस्ति। महाकवि कालिदासेन इक्ष्वाकुवंशीयानां राज्ञां वर्णनं रघुवंशे कृतम् अस्ति। पुनः पठामः रघुवंशविषये। रघुवंशं महाकाव्यम् इदं 19 सर्गाणां महाकाव्यम् अस्ति। एतेषु सर्गेषु महाकविना कालिदासेन इक्ष्वाकुवंशीयानां 29 राज्यां वर्णनं कृतम् अस्ति। रघुवंशे 19 सर्गाः सन्ति। रघुवंशे इक्ष्वाकुवंशीयानां 29 राज्यां वर्णनम् अस्ति इति तु स्पष्टम् एव। भवद्भिः अस्य स्मरणं करणीयम्। द्वितीयं कुमारसम्भवं महाकाव्यम्। इदं महाकाव्यं 17 सर्गेषु विभक्तम् अस्ति। अस्मिन् महाकाव्ये शिवपार्वत्योः विवाहस्य, कार्तिकेयस्य जन्मनः, तेन च तारकासुरस्य हननस्य कथा वर्णिता अस्ति। कुमारसम्भव महाकाव्ये कति सर्गाः सन्ति? 17 सर्गाः सन्ति। अस्मिन् महाकाव्ये कस्य वर्णनम् अस्ति? अस्मिन् महाकाव्ये शिवपार्वत्योः विवाहस्य, अनन्तरं कार्तिकेयस्य जन्मनः, अनन्तरं कार्तिकेयेन तारकासुरस्य हननस्य कथा वर्णिता अस्ति। पुनः कुमारसम्भवं पठामि। कुमारसम्भवस्य विषये इदं महाकाव्यं 17 सर्गेषु विभक्तम् अस्ति। अस्मिन् महाकाव्ये शिवपार्वत्योः विवाहस्य, कार्तिकेयस्य जन्मनः, तेन केन कार्तिकेयेन, स्कन्दकार्तिकेयेन तारकासुरस्य हननस्य कथा वर्णिता अस्ति। महाकवि कालिदासस्य 3 नाटकानि सन्ति। प्रथमं नाटकं मालविकाग्निमित्रं नाटकम्। इदं 5 अङ्कानां नाटकम् अस्ति। अस्मिन् नाटके विदिशा प्रदेशस्य राज्ञः अग्निमित्रस्य, मालवदेशस्य च राजकुमार्याः मालविकायाः प्रेमप्रसङ्गः, परिणयस्य वर्णितः अस्ति। परिणयः इत्युक्ते विवाहः। अग्निमित्रस्य मालविकायाः च परिणयः अस्मिन् वर्णितः अस्ति। नाटकम् इदं कालिदासस्य प्रारम्भिककृतिः मन्यते। पुनः पठामः मालविकाग्निमित्रं नाटकम्। इदं 5 अङ्कानां नाटकम् अस्ति। कति अङ्कानां नाटकम् अस्ति? 5 अङ्कानां नाटकम् अस्ति। अस्मिन् नाटके विदिशा प्रदेशस्य राज्ञः अग्निमित्रस्य, मालवदेशस्य च राजकुमार्याः मालविकायाः प्रेमप्रसङ्गः, परिणयश्च वर्णितः अस्ति। नाटकमिदं कालिदासस्य प्रारम्भिककृतिः मन्यते। द्वितीयम् अभिज्ञानशाकुन्तलं नाटकम्। इदं कालिदासस्य विश्वविख्यातं नाटकम् अस्ति। अस्मिन् 8 अङ्काः सन्ति। अस्मिन् कति अङ्काः सन्ति? अस्मिन् 8 अङ्काः सन्ति। एतेषु अङ्केषु राज्ञः दुष्यन्तस्य, शकुन्तलायाश्च परिणयकथा वर्णिता अस्ति। अभिज्ञानशाकुन्तले किं वर्णितम् अस्ति? अभिज्ञानशाकुन्तले दुष्यन्तस्य, शकुन्तलायाश्च परिणयकथा वर्णिता अस्ति। अस्य नाटकस्य सम्बन्धी सूक्तिरियं प्रसिद्धा अस्ति। कालिदासस्य सर्वस्वम् अभिज्ञानशाकुन्तलम् इति सूक्तिः। एतस्मात् कारणादेव कालिदासोऽयं विश्वकविः सञ्जातः। विश्वस्य अनेकभाषासु अस्य अनुवादः कृतः अस्ति। विद्यार्थिनः
भवन्तः जानीयुः यद् अभिज्ञानशाकुन्तलं महाकवेः कालिदासस्य सर्वश्रेष्ठा रचना अस्ति। अस्य कारणादेव कालिदासः विश्वकविः इति नाम्ना प्रसिद्धः अभवत्। अभिज्ञानशाकुन्तलं विषये पुनः पठामः। इदं कालिदासस्य विश्वविख्यातं नाटकम् अस्ति। अस्मिन् 8 अंकाः सन्ति। अस्मिन् कति अंकाः सन्ति? अस्मिन् 8 अंकाः सन्ति। एतेषु अंकेषु राज्ञः दुष्यन्तस्य शकुन्तलायाश्च परिणयकथा वर्णिता अस्ति। अस्य नाटकस्य सम्बन्धी सूक्तिरियं प्रसिद्धा। कालिदासस्य सर्वस्वम् अभिज्ञानशाकुन्तलम्। अस्य नाटक सम्बन्धी सूक्ति अस्ति कालिदासस्य सर्वस्वम् अभिज्ञानशाकुन्तलम्। एतस्मात् कारणादेव कालिदासोऽयं विश्वकविः सञ्जातः। विश्वस्य अनेकभाषासु अस्य अनुवादः कृतः अस्ति। विक्रमोर्वशीयं तृतीयं नाटकम्। इदं 5 अंकानां नाटकम् अस्ति। मालविकाग्निमित्रम् अपि 5 अंकानां नाटकम् अस्ति। विक्रमोर्वशीयम् अपि 5 अंकानां नाटकम् अस्ति। एतस्य पञ्चाङ्केषु यानी अस्य नाटकस्य पञ्चाङ्केषु राज्ञः पुरुरवा महोदयस्य तथा उर्वशी अप्सरसः परिणयकथा वर्णिता अस्ति। पुरुरवा महोदयस्य उर्वशी अप्सरसः परिणयकथा वर्णिता अस्ति अस्मिन् नाटके। कालिदासेन संभवतः तात्कालिक समाजस्य अवस्थायाः चित्राकर्षणाय एतस्य नाटकस्य रचना कृता। कालिदासः अस्मिन् नाटके तात्कालिक समाजस्य स्थितेर्वर्णनं कृतवान्। पुनः विक्रमोर्वशीयम् इति नाटकस्य विषये पठामः। इदं 5 अंकानां नाटकम् अस्ति। एतस्य पञ्चाङ्केषु राज्ञः पुरुरवा महोदयस्य तथा उर्वशी अप्सरसः परिणयकथा वर्णिता अस्ति। कालिदासेन संभवतः तात्कालिक समाजस्य अवस्थायाः चित्राकर्षणाय एतस्य नाटकस्य रचना कृता। खण्डकाव्यं गीतिकाव्यं च। खण्डकाव्यं मेघदूतम्। मेघदूतम् इदम् एकं खण्डकाव्यम् अस्ति। खण्डकाव्यस्य लक्षणं कविराज विश्वनाथेन स्वलाक्षणिकग्रन्थे साहित्यदर्पणे उक्तम् अस्ति। खण्डकाव्यं भवेत् काव्यस्यैकदेशानुसारि च। अस्य मेघदूतस्य भागद्वयम् अस्ति। पूर्वमेघः उत्तरमेघश्च। अस्मिन् खण्डकाव्ये एकस्य वियोगिनः यक्षस्य वर्णनं कृतम् अस्ति। स्वीयकर्तव्यप्रमादवशात् सः इत्युक्ते सः यक्षः यस्य चर्चा चलति अत्र, सः भार्यातः 1 वर्षाय पृथक् भूत्वा रामगिरिपर्वते निवसति। सः रामगिरौ निवसन् मेघं दूतं मत्वा स्वीय संदेशं भार्यां प्रति प्रेषयति। सः यक्षः यतो हि स्वभार्यातः दूरे निवसति, अतएव सः स्वसन्देशं मेघमाध्यमेन स्वभार्यां प्रति प्रेषयति। पूर्वमेघे यक्षेण अलकापुरीपर्यन्तं गन्तुं निर्दिष्टमार्गस्य वर्णनं कृतम् अस्ति। पूर्वमेघे भारतस्य भौगोलिकक्षेत्राणां वर्णनम् अस्ति, येन कालिदासः भूगोलज्ञाने अतीव उत्कृष्टः विद्वान् आसीत् इति ज्ञानं भवति। उत्तरमेघे यक्षेण भार्यायै प्रदत्तः सन्देशः वर्णितः अस्ति। ऋतुसंहारः गीतिकाव्यम्। अस्मिन्
ऋतुसंहारे गीतिकाव्ये षड् ऋतूनां मनोरमं वर्णनं कृतम् अस्ति। अर्थात ऋतुसंहारे षड् ऋतूनां मनोरमं वर्णनं रम्यं च वर्णनं कृतम् अस्ति इति। धन्यवादाः।